नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने आत्मनेपदी धातुओं के लंग लकार के रूपों का अभ्यास किया। अब हम इस पाठ में लोट लकार के विषय में जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणार्थं समागतेभ्यः भवद्भ्यः सर्वेभ्यः स्वागतम्। गतकक्ष्यासु भवतां कृते आत्मनेपद विषये लट् लृट् लङ् लकाराणां परिचयः कृतः। एवं तेषु लकारेषु वाक्यप्रयोगाः कथं भवन्ति इति विषयेपि बोधितमस्ति। अतः विशिष्य अस्यां कक्षायां लोट् लकारस्य रूपाणि कथं भवन्ति, वाक्यप्रयोगेषु तेषां स्थितिः कथं भवति इति विषये कथयामि, सावधानतया शृण्वन्तु। ततः पूर्वं पूर्वतनपठितानां लङ्लकारस्य रूपाणां परिचयः अधुना क्रियते। अस्माकं देशे महात्मा गान्धिः अजायत इत्येकं रूपं, तत्र अजायत इति लङ्लकारप्रयोगः। एवमेव अत्र मेधावी छात्रः पुरस्कारम् अलभत इत्यत्र अलभत इति आत्मनेपद लङ्लकारप्रयोगः। एवमेव सः पराजयेन अलज्जत इत्यत्र अलज्जत इति लङ्लकारप्रयोग इति छात्राः सर्वे प्रायः जानन्त्येव। भो छात्राः, इदानीं लङ्लकारस्य रूपाणि वाक्यप्रयोगेषु कथं भवन्ति इति विषये एकैकं वाक्यं वदतु। आदौ भवान् वदतु। गुजरात राज्ये भूमिः अकम्पत। समीचीनं। विज्ञान क्षेत्रे अमेरिका देशः ऐदथ। समीचीनं। श्रीहरिः बलिम् अयाचत। शोभनं। छात्रः गृहकार्यम् अकुरुत। शोभनं। सः परीक्षायाम् उत्तीर्णताम् अलभत। शोभनं। सीता पुष्पम् अचिनुत। ओ समीचीनं। स्वातन्त्र्यानन्तरम् अस्माकं देशः अवर्धत। ओ अवर्धत। भवान्। दशरथः पुत्रकामेष्ठिम् अयजत। भवान्। चोरः वस्तूनि अचोरयत। अचोरयत। भवान्। छात्रः गुरुम् अवन्दत। शोभनं। बालिका गृहे अवर्तत। कपिः फलं प्राप्य अमोदत। एवं रीत्या लोट् लकारस्य प्रयोगानपि इदानीं वयम् अवगच्छामः। तत्र लोट् लकारस्य प्रयोगाः एवं भवन्ति। छात्रः गृहे वर्तताम्, निर्धनः धनं लभताम्, वृक्षः कम्पताम्, भूमिः मा कम्पताम्, याचकः सर्वान् याचताम्, माता ओदनं पचताम् इत्येवं रीत्या रूपाण्यपि वाक्येषु प्रयोक्तुं शक्यते। एतेषु वाक्येषु एतानि लोट् लकारस्य रूपाणि भवन्ति। यथा वर्ततां, वर्धतां, पचताम्। एवं रीत्या सर्वेषां धातूनामपि आत्मनेपदे लोट् लकार रूपाणि भवितुमर्हन्ति। दुलभश् प्राप्तौ इति धातुः, तस्य लोट् लकारस्य रूपाणि एवं भवन्ति। अहं कथयामि, भवन्तः सर्वे वदन्तु। लभताम्, लभताम्, लभेताम्, लभेताम्, लभन्ताम्, लभन्ताम्, लभस्व,
लभस्व लभेथां लभेथां लभध्वं लभध्वं लभै लभै लभावहै लभावहै लभामहै लभामहै अनेनैव क्रमेण एधधातोः लोट् रूपाणि वदन्तु। एधताम् एधेताम् एदन्ताम् एधस्व एधेताम् एदध्वम् एधै एदावहै एदामहै। एवमेव स्पर्धधातोः रूपाणि कथं भवन्ति इति वदन्तु। स्पर्धताम् स्पर्धेताम् स्पर्धन्ताम् स्पर्धस्व स्पर्धेताम् स्पर्धध्वम् स्पर्धै स्पर्धावहै स्पर्धामहै। बहु समीचीनं। वर्धताम, एधताम, लभताम आदि लोट लकार के रूप हैं। लोट लकार के रूप कैसे होते हैं यह आपने देख लिया होगा। एवं रीत्या इदानीं लोट् रूपाण्यपि अवगतान्येव खलु। एवं रीत्या लोट् लकारस्य रूपाणि अवगतानि। वाक्येषु तेषां प्रयोगः कथं भवति इति प्रायः छात्राः जानन्ति इत्यहं मन्ये। भवती वदतु। सर्वे जनाः मोदन्ताम्। भवती वदतु। भारतीयाः गौरवं लभन्ताम्। मित्र भवान् प्रथमां श्रेणीं लभताम्। मित्र भवान् प्रथमं स्थानं लभताम्। त्वं कार्यं कुरुष्व। त्वं धनं लभस्व। हे सखी मा लज्जताम्। सखी मा कम्पताम्। अस्य कारणं किमिति ऊहताम्। यूयं वीक्षध्वम्। मूर्तौ माला शोभताम्। सस्यानि शीघ्रं वर्धन्ताम्। लोट लकार के रूपों का वाक्यों में प्रयोग कैसे किया जाता है यह भी आप जान चुके हैं। अहमिदानीम् एकवचनान्त प्रयोगं करिष्यामि। तत् बहुवचनान्तेन विपरिणामं कृत्वा छात्रैः वक्तव्यं। वृक्षे फलं वर्धताम्। वृक्षे फलानि वर्धन्ताम्। इदानीं सर्वे मिलित्वा वदन्तु। बालः मोदताम्। बालाः मोदन्ताम्। भक्तः देवं सेवताम्। भक्ताः देवं सेवन्ताम्। कश्चिदपि भारतीयः न लज्जताम्। केचिदपि भारतीयाः न लज्जन्ताम्। दुष्टः जनः म्रियताम्। दुष्टाः जनाः म्रियन्ताम्। महिला पुत्रं वीक्षताम्। महिलाः पुत्रं वीक्षन्ताम्। सर्वः शीघ्रं प्रतिष्ठताम्। सर्वे शीघ्रं प्रतिष्ठन्ताम्। अहं स्पर्धै। वयं स्पर्धामहै। हारे मणिः शोभताम्। हारे मणयः शोभन्ताम्। त्वं वर्धस्व। यूयं वर्धध्वम्। एवं रीत्या छात्रैः लोट् लकारस्य सर्वाणि रूपाणि अवगतानि। इतः परं विधिलिङ्ग् लकारस्य रूपाणि कथं भवन्ति इति विषये चिन्तनं कुर्मः। इदानीं विधिलिङ्ग् लकारस्य रूपाणि वाक्येषु कथं भवन्ति इति अहं प्रदर्शयामि। तत्र छात्रस्य उपस्थितिः वर्तेत। विद्याशीलः छात्रः प्रथमश्रेणीं लभेत। छात्रः गृहकार्यं सम्यक् कुर्वीत। माता चित्रान्नं रुचिकरं पचेत। भिक्षुकः योग्यं दातारं याचेत। इत्यादिषु वर्तेत, लभेत, येधेत, कुर्वीत, पचेत इत्यादि रूपाणि लिङ्लकारस्य रूपाणि भवन्ति। इदानीं विधिलिङ्लकारस्य सर्वाणि रूपाणि
कथं भवन्ति इति अहं प्रदर्शयामि। अहं कथयामि, आदौ सर्वे कथयन्तु। मोदेत मोदेत मोदेयातां मोदेयातां मोदेरन् मोदेरन् मोदेथाः मोदेथाः मोदेयाथां मोदेयाथां मोदध्वं मोदध्वं मोदेय मोदेय मोदेयावहि मोदेयावहि मोदेयामहि। मोदेयामहि। एवमेव लज्जधातोः रूपाणि कथयामः। वदन्तु। लज्जेत लज्जेत लज्जेयातां लज्जेयातां लज्जेरन् लज्जेरन् लज्जेथाः लज्जेथाः लज्जेयाथां लज्जेयाथां लज्जध्वं लज्जध्वं लज्जेय लज्जेय लज्जेयावहि लज्जेयावहि लज्जेयामहि। लज्जेयामहि। स्वर्गकामः यजेत पापभारात् भूमिः कंपेत तन्तुवायः वस्त्राणि चिन्वीत छात्राणां बुद्धिः वर्धेत। वाक्येषु एवं रीत्या लिङ्लकार प्रयोगः भवति। एवं रीत्या लिङ्लकारम् उपयुज्य वाक्यानि प्रयोक्तुं छात्राः शक्नुवन्ति वा? आम् शक्नुमः। भवान् वदतु। दुष्टः अवमानेन लज्जेत। साधु। छात्राः उत्तरम् ऊहेरन्। शोभनम्। चोरः भयेन कंपेत। समीचीनम्। मयि सद्गुणः वर्धेत। यूयं नववादने अत्र वर्तध्वम्। त्वं तत्र वर्तेथाः। कविः यशः तन्वीत। सः शीघ्रं प्रतिष्ठेत। शोभनम्। अतिथिः एतत् आसनम् अलङ्कुर्वीत। भवान् सम्यक् परीक्षेत। उत्तमं वस्तु विक्रीणीत। भवान् तेषु उत्तमं पुष्पं विचिन्वीत। तर्हि इदानीं छात्राः विधिलिङ्लकार प्रयोगान् कर्तुं कुशलाः सम्पन्नाः। अतः इदानीं लिङ् प्रयोगाः एवं लोट् प्रयोगाश्च लोके यद्यपि दृश्यन्ते, परन्तु प्रधानतया लोके लिङ् प्रयोगकरणसमये लोट् प्रयोगः दृश्यते। अतः वयं कथं चिन्तयामः? लोट् प्रयोगाणां विषये यथा अस्माकं रुचिः भवति, तथा लिङ् प्रयोगाणां विषये रुचिः न प्रदर्श्यते लोके। तावता लिङ् प्रयोगाः न सन्ति इति न चिन्तनीयम्। एवं रीत्या लोट् प्रयोगाः भवन्ति, लिङ् प्रयोगाश्च भवन्ति। एतयोः प्रायः समानार्थकत्वं दृश्यते। वर्धेत लभेत लज्जेत आदि विधि लिंग लकार के रूप हैं। विधि लिंग लकार के रूप कैसे होते हैं यह भी आप जान गए होंगे। व्यवहार में सामान्यतः विधि लिंग लकार के स्थान पर लोट लकार का प्रयोग किया जाता है। अहमिदानीम् एकं सुभाषितं श्रावयामि, सावधानतया शृण्वन्तु। दानेन भूतानि वशीभवन्ति, दानेन वैराण्यपि यान्ति नाशम्। दानेन भूतानि वशीभवन्ति, दानेन वैराण्यपि यान्ति नाशम्। परोऽपि बन्धुत्वमुपैति दानैः, परोऽपि बन्धुत्वमुपैति दानैः, दानं हि सर्वव्यसनानि हन्ति, दानं हि सर्वव्यसनानि हन्ति।
व्यसनानि हन्ति दानेन भूतानि वशीभवन्ति दानेन वैराण्यपि यान्ति नाशम् परोऽपि बन्धुत्वमुपैति दानैः दानं हि सर्वव्यसनानि हन्ति दानं हि सर्वव्यसनानि हन्ति अस्मिन् सुभाषिते दानस्य वैशिष्ट्यं बोध्यते। दानेन किं भवति इति चेत् ये अस्माकं वैरिणः सन्ति ते सर्वेपि अस्माकं मित्राणि भवन्ति। नाम तत्र अन्तर्गतं विद्यमानं शत्रुत्वमपि अपहाय मित्रत्वं सम्पादयति। एवं सर्वे प्राणिनः अस्माकम् अनुचराः भवन्ति। नाम सर्वे प्राणिनः अस्मदधीनाः भवन्ति। एवमेव यदि कस्यचित् बान्धवाः न सन्ति चेत् दानेन बन्धुत्वमपि आगच्छति। सर्वे अस्माकं बान्धवाः भवन्ति। दुर्व्यसनान्यपि निर्मूल्य अस्मान् अन्यानपि सन्मार्गे स्थापयति। एवं दानगुणस्य वैशिष्ट्यम् अस्मिन् सुभाषिते प्रतिपादितम्। इस सुभाषित में दान की महिमा का वर्णन किया गया है। दान से सभी प्राणी वशीभूत होते हैं। दान से शत्रुता का भी नाश हो जाता है, पराया व्यक्ति भी मित्र बन जाता है। अतः इस दान से सभी भौतिक दुख दूर हो जाते हैं। अहमिदानीम् एकां कथां श्रावयामि, सावधानतया शृण्वन्तु। एकदा नृसिंहः स्वभक्तं प्रह्लादम् एवम् अवदत्, भो किमपि वरं याचतु इति। तदानीं प्रह्लादः उक्तवान्, अहमेकाकी वैकुण्ठम् आगन्तुं मोक्षं प्राप्तुं वा नेच्छामि, सर्वान् वैकुण्ठं नेतुम् अवसरः दीयतामिति। तदानीं विष्णुः पृष्टवान्, किं सर्वे वैकुण्ठम् आगन्तुम् इच्छन्ति वा इति। अतः भवान् एवं करोतु, सर्वेषां सकाशं गत्वा पृच्छतु, यदि ते वाञ्छन्ति चेत् अहं नयामि इति। तदानीं प्रह्लादः अन्येषां सकाशं गत्वा पृष्टवान्। तदानीम् आदौ ब्राह्मणानां सकाशं गत्वा पृष्टवान्, किं भो ब्राह्मणाः भवन्तः सर्वे वैकुण्ठम् आगन्तुम् इच्छन्ति वा इति। तदानीं ब्राह्मणाः एवम् अवोचन्, इदानीं वयम् अन्येषु कार्येषु मग्नाः स्मः। मम पुत्रादयः इदानीं गुरुकुलेषु पठन्ति। तेषाम् आगमनात् परं तेषां विवाहादिकं कर्तव्यम्, एवं यज्ञयागादिकमपि कर्तव्यमस्ति। अतः इदानीम् आगन्तुं वयं न शक्नुमः, कालान्तरे आगमिष्यामः इति। तदनन्तरम् अयं प्रह्लादः सन्यासिनां सकाशं गत्वा पृष्टवान्। तदानीं ते उक्तवन्तः, वयम् इदानीमेव मुक्ताः स्मः, पुनः इदानीम् अस्माकं ये शिष्याः सन्ति तेषां कृते ज्ञानबोधनार्थम् अत्र अवश्यं स्थातव्यम्, अतः वयमपि इदानीम् आगन्तुं न शक्नुमः इति। एवं रीत्या प्रह्लादः राज्ञः सकाशं गतवान्, राजानं पृष्टवान्। तदानीं राज्ञापि एवमेव उक्तं, वणिजां सकाशे गत्वा पृष्टवान्। तदानीं तेपि वयमिदानीं व्यापारे मग्नाः स्मः, अतः आगन्तुं न शक्नुमः इत्युक्तवन्तः। एवं सेवकानां सकाशे गत्वा पृष्टवान्, तेपि एवमेव उक्तवन्तः। पक्षिणां सकाशं गत्वा पृष्टवान्, तेपि तथैव उक्तवन्तः। पशूनां सकाशे गत्वा पृष्टवान्,
तेपि तथैव उक्तवन्तः। अन्ते प्रह्लादः एकस्य वराहस्य सकाशं गत्वा पृष्टवान्। तदानीं वराहः एवं पृष्टवान्, वैकुण्ठे किं लभ्यते इति। तदा प्रह्लादः उक्तवान्, वैकुण्ठे कस्यापि आवश्यकता नास्ति, किमपि न लभ्यते इति। तर्हि किमपि न लभ्यते चेत् किमर्थं वैकुण्ठगमनम् इति वराहः उक्तवान्। अतः अनेन किं ज्ञायते, एवं रीत्या सर्वे स्वस्वव्यापारेषु मग्नाः सन्ति, वैकुण्ठं गन्तुं न कोऽपि इच्छति। कथायाः अर्थं सर्वे ज्ञातवन्तः खलु? आम् ज्ञातवन्तः। धन्यवादाः। नमो नमः। नमो नमः। इसी के साथ अब यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।